हरिद्रा गणेश कवचम. ईश्वर उवाच शृणु प्रवक्ष्यामि कवचम सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचम देवी गणेशस्य मनुञ्जपेत सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धयो जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकं पातु बाहुयुग्मं सदत्मम विघ्नहर्ता च हयूदरे विघ्नकर्ता च लिंगके गजवक्र कटिदेशे एकदन्तो नितंबके लंबोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीतिमां पातु पादयोगे सदा जापकः सर्वदा पातु जानुजंघे गणाधिपः हरिद्रः सर्वदा पातु सर्वांग गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्न विनाशनम् सर्वसिद्धिकरं साक्षात् सर्वपापमोचनं सर्वसंपत्प्रदं साक्षात् क्षयंकरं ग्रहपीडा ज्वरारोगा चान्ये गुणादेव नाशमायान्ति तत्क्षणात् धनजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महेशानि कवचस्य च भूतले किमत्यै रसदालयै यत्रायुः व्ययतामियात् इति विश्वसारतन्त्रे हरिद्रा गणेश कवचं सम्पूर्णम्।